भगवत् भवद्वेषिणि विशालबुद्धे पुल्लारायतपत्रनेत्र येन त्वया भारततैलपूर्ण प्रज्वालितो ज्ञानमतीव प्रपन्नः पाय स्तोत्रवेत्रैकपाण ज्ञानमुद्राय गीतामृतदुहे नमः। सर्वोपगावो दुग्धा गोपालनन्दन पार्थो वत्सः सुधीर्भोक्ता दुग्धं गीतामृतं महत् वसुतं एवं कंसचाणूरमर्दनं परमानन्दम् तटा जयद्रथजल गान्धारनीलोत्पला शल्यभगवती कृपेल अश्वत्थामविकर्णपुरमकरा दुर्योधनावर्तिनी सोत्तीर्णा खलु पाण्डवैरणनदि कैवल्यः केशव पाराशर्यवचः सर्वं नाख्यानककेसरं हरिकथा सम्बोधना बोधितम् लोके सज्जन षट्पदैरहरः पेपीयमानं मुदा भूयात् भारत पंकजम् परिमल प्रध्वंसि न श्रेयोति वाचालं पंगुं लङ्घयते गिरिम् कृपातमं वन्दे परमानन्दमाधवम् यं ब्रह्मा वरुण रुद्रमरुतस्तुन्वैस्तवैः वेदैः गायन्ति अध्यायः पठामः। ध्वनिः सम्यक् न श्रूयते महोदय। सम्यक् न श्रूयते। ध्वनिः सम्यक् न श्रूयते। न श्रूयते वा? किमभवत् महोदय? इदानीं श्रूयते वा? आम् आम्, इदानीं श्रूयते। श्रूयते इदानीं? इदानीं श्रूयते। सर्वेषां नमस्कारः। वयं
चतुर्दशः अध्यायः समापितवन्तः। अधुना अद्य नूतनस्य अध्यायस्य वयम् आरम्भं कुर्मः। पञ्चदशः अध्यायः। पञ्चदशः अध्यायः पुरुषोत्तमयोगः इति तस्य नाम। पुरुषोत्तमयोगः इति अध्यायः केचन प्रथमतया अपि पठन्ति, अथवा योगः इति 12 अध्यायः अथवा 5 अध्यायः अपि केचन पठनस्य आरम्भं कुर्वन्ति। तत्रत्य किञ्चित् कठिनविषयः एव। ब्रह्मविषये एव तत्र सम्यक् प्रतिपादयति। अधुना श्रूयते वा महोदय? आशुतोष जी सम्यक् श्रोत्यते? नास्ति महोदय, मध्ये कट् जायमानमस्ति। मध्ये मध्ये सम्यक् न अत्र श्रूयते। नेट्वर्क् प्राब्लम् अस्ति। तदेव सम्यक् न श्रूयते महोदय। न श्रूयते ले? तत्र लिखित्वा अपि प्रदर्शयति, अत्र नेट्वर्क् सम्यक् नास्ति इति। अहम् एकप्रशिक्षणवर्गे अस्मि, तत्र एव उपविश्य पाठयन् अस्ति। अत्र 15 दिनात्मकः एकः वर्गः चलति। तत्रैव अधुना अहम् अस्मि। इदानीं श्रूयते किल? शृणोति चेत् अनन्तरम्। आम् इदानीं श्रूयते। इदानीं श्रूयते। यदा कदापि न श्रूयते चेत् कोऽपि उद्घाट्य विवेक जी वा आशुतोष जी वा वदतु। वयम् इदानीम् एतस्य अध्यायस्य आरम्भं कुर्मः। तत्र श्लोकः अस्ति, प्रथमः श्लोकः भगवाच। वयम् तादृशरीत्या एव प्रथमतया श्लोकं पठामः वयं। तदनन्तरं तस्य पदच्छेदः, अनन्तरं तस्य अर्थः सर्वं वयं पश्यामः। भवतु, इदानीं तस्य पठनं कुर्मः। ऊर्ध्वमूलमधः शाखमश्वत्थं प्राहुरव्ययं छन्दांसि पर्णानि यस्तं वेद स वेदवित्। ऊर्ध्वमूलमधः शाखमश्वत्थं प्राहुरव्ययं छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। वयं सर्वे मिलित्वा इदानीं पठितुं शक्नुमः। भवन्तः म्यूट् मध्ये सन्ति चेदपि सर्वे पठन्तु, तदा एव वयं श्लोकान् पठितुं शक्नुमः। श्रीभगवानुवाच। श्रीभगवानुवाच। तद् म्यूट् करोतु, कोऽपि तत्र श्रूयते। ऊर्ध्वमूलमधः शाखमश्वत्थं प्राहुरव्ययं छन्दांसि यस्य पर्णानि
यस्थं वेद स वेदवित् ऊर्ध्वमूलमधः शाखमश्वत्थं प्राहुरव्ययं छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। इदानीं तस्य पदच्छेदः अस्माभिः द्रष्टव्यः। पदच्छेदं पश्यामः। तत्र परिवर्तयतु हरिमहोदय। हरि अस्ति वा? हरिजि आम् अस्मि महोदय। परिवर्तयतु। मया परिवर्तयितुं न शक्यते किल, भवानेव कृतवान् अस्ति। अन्वयम् अल अन्वयं न पदच्छेदः। उत्तमम्। ऊर्ध्वमूलम् अधः शाखम् अश्वत्थम् आहुः अव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। इदानीं पश्यतु। ऊर्ध्वमूलम् ऊर्ध्वमूलम् अधशाखम् अश्वत्थम् मिलित्वा अस्ति तत्र। ऊर्ध्वमूलमधशाखमश्वत्थम् अनन्तरं प्राहुरव्ययम् प्राहुः अव्ययम् छन्दांसि यस्य पर्णानि यः तं यस्तं वेद सः वेदवित्। पदानि वदामि एकवारमपि। ऊर्ध्वमूलम् अधः शाखम् अश्वत्थं प्राहुः अव्ययम् छन्दांसि यस्य पर्णानि यः तं वेद सः वेदवित्। इदानीं पदार्थं पश्यामः। हरिजी पदार्थं करोतु। ऊर्ध्वमूलम् आदिपुरुषः परमेश्वररूपमूलम्। ऊर्ध्वम् इत्युक्ते उपरि उपरि एव तद् मूलमस्ति इति तस्य अत्र कः अर्थः इत्युक्ते अत्र कः अर्थः भवति तस्य? आदिपुरुषः इत्युक्ते परब्रह्मस्वरूपं परमात्मा स्वरूपमस्ति। यद् मूलस्वरूपमस्ति तद् ऊर्ध्वमस्ति। किमर्थम् ऊर्ध्वमस्ति इति सर्वं वयं शाङ्करभाष्ये सम्यक् तस्य विवरणं करोति। तस्मिन् समये वयं तस्य विवरणं पश्यामः। अधशाखं ब्रह्मरूपम् एव मुख्यशाखा तस्य। अधः शाखं तस्य शाखा तस्य यद् शाखा भवति तद् अधः अस्ति इत्यर्थः। मूलम् उपरि अस्ति, ततः अधः प्रथम शाखा भवति इत्यर्थः। अश्वत्थम् अश्वत्थवृक्षम् एव अत्र संसारः। अत्र कः अर्थः? अश्वत्थवृक्षः इत्युक्ते एक उदाहरणरूपेण तद् अस्मान् वदति। तस्य पर्णानि कानि सन्ति, तस्य शाखा कथं भवति, अनन्तरं तस्य मूलं किम् अस्ति, तत्र परब्रह्म स्वरूपं यदस्ति ततः कथं सृष्टिः अधः अधः आगच्छति तदेव अत्र प्रतिपादयति। अश्वत्थम् इत्युक्ते अश्वत्थवृक्षम् एव अत्र तदेव अत्र संसारः इति वदति। प्राहुः कथ्यते
अव्ययमस्ति अविनाशी इत्युक्ते अव्ययम् इत्युक्ते नाशः न भवति अव्ययम् इत्यर्थः इत्युक्ते ऊर्ध्वमूलम् अधःशाखम् अश्वत्थं प्राहुः अव्ययम् अनंतर पंक्तेः छन्दांसि इत्युक्ते छन्दः इत्युक्ते वेदः अत्र यस्य पर्णानि तस्य वृक्षस्य पर्णानि कानि छन्दांसि वेदाः एव तस्य पर्णानि यः पुरुषः तं संसाररूपं तं वृक्षं वेदः जानाति वेद इत्युक्ते जानाति अवगमनं ज्ञानं सः वेदवित् वेदानां तात्पर्यं यः जानाति सः एव वेदवित् इति अत्र वदति इदानीं तस्य पदार्थं वयं दृष्टवन्तः अग्रे तस्य अन्वयं प्रति वयं गच्छामः अन्वयं स्थापयतु ऊर्ध्वमूलम् अधः शाखम् अश्वत्थम् अव्ययं प्राहुः छन्दांसि यस्य पर्णानि तं यः वेद सः वेदवित् पुनः विपश्यामः ऊर्ध्वमूलम् अधःशाखम् अश्वत्थम् अव्ययं प्राहुः छन्दांसि यस्य पर्णानि तं यः वेद सः वेदवित् इति तस्य अन्वयः सामान्य तात्पर्यार्थम् अस्ति अत्र परमार्थरूपम् अश्वत्थवृक्षरूपेण प्रदर्श्यते ऊर्ध्वमूलमधःशाखम् अश्वत्थं प्राहुरव्ययम् इत्युक्ते अत्र परमार्थरूपं यदस्ति तद् अश्वत्थवृक्षरूपेण प्रदर्श्यते अस्य च मूलं यत् आदिपुरुषरूपम् उपरि विद्यत् मुख्यशाखा यद् ब्रह्मरूपं तद् अधः वर्तते पश्यतु अस्य च मूलं यदस्ति इत्युक्ते आदिपुरुषरूपं तद् उपरि अस्ति इति वदति अनन्तरं मुख्यशाखा तस्य तद् ब्रह्मरूपं तद् अधः अस्ति इति वदति तदेव ऊर्ध्वमूलम् अधःशाखम् अश्वत्थं प्राहुरव्ययम् अस्य पर्णाः साक्षात् श्रुतयः अस्य वृक्षस्य पर्णाः एव श्रुतयः इति वदन्ति यः पुरुषः अस्य वृक्षस्य परमार्थतत्त्वम् अवगच्छति सः एव वेदवित् अस्ति सः एव वेदवित् सः एव वेदं जानाति सः एव ज्ञानी अस्ति इत्यर्थः सामान्य अर्थः कः अस्ति अत्र परमार्थरूपम् अश्वत्थवृक्षरूपेण वदति अनन्तरं तस्य आदिपुरुषस्य तद् रूपम् उपरि अस्ति मूलम् उपरि अस्ति इति वदति तस्य मुख्यशाखा तस्य वृक्षस्य मूलं सदा सामान्यतया मूलं कुत्र भवति अधः भवति किन्तु मूलमेव प्रथमं भवति किल तस्मादेव बीजतः मूलं प्रथमं गच्छति तदेव प्रथमम् आसीत् इत्यर्थे एतत् ऊर्ध्वमूलम् एकवृक्षं कथं भवति इति अस्माकम् अवगमनाय वदति तस्य मूलं तद् एव उपरि अस्ति अनन्तरं तस्य किम् अस्ति तस्य मुख्यशाखा यत् ब्रह्मरूपं तद् अधः वर्तते अस्य च पर्णाः तस्य वृक्षस्य पर्णानि कानि सन्ति साक्षात् श्रुतयः पर्णम् इति नपुंसकलिङ्गे अस्ति अस्य च पर्णं तद् कथं भवति साक्षात्
श्रुतयः वेदाः तत्तु अधः अस्ति। उपरि मूलमस्ति, अनन्तरं शाखाः सन्ति, अनन्तरं तस्य पर्णानि सन्ति। यः पुरुषः अस्य वृक्षस्य परमार्थतत्त्वम् अवगच्छति, यः एतादृशम् अवगमनं करोति, इत्युक्ते उपरि प्रथमम् इत्यर्थे वदति वेदाः सन्ति। वेदाः न तत्र मूलं रूपं यदस्ति तद्। तदनन्तरं किम् अस्ति इति वदति, तदनन्तरं तस्य अधः शाखाः, तदनन्तरं वेदाः पर्णानि इति उक्तवन्तः। तद् कः जानाति, सः एव वेदवित् इति वदति, सः एव वेदज्ञः, सः एव ज्ञानी इति सामान्यः अर्थः। एकवारमपि श्लोकं पश्यामः। ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययं छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। अत्र तस्य शाङ्करभाष्ये आचार्यैः किम् उच्यते इति वयं पश्यामः। अस्य अध्यायस्य आरम्भसमये एव सः किञ्चित् विवरणं ददाति भाष्ये। यस्मात् मदधीनं कर्मिणां कर्मबलं ज्ञानिनां च ज्ञानबलम् अतो भक्तियोगेन मां ये सेवन्ते ते मत्प्रसादात् ज्ञानप्राप्तिक्रमेण गुणातीतमोक्षं गच्छन्ति। किमु वक्तव्यम्, आत्मनः तत्त्वमेव सम्यक् विजानन्तः इति अतो भगवान् अर्जुनेन अपृष्ट अपि आत्मनः तत्त्वं विवक्षुः उवाच। कथं वदति इत्युक्ते ऊर्ध्वमूलम् इत्यादिना इति आरम्भे एव भाष्ये वदति। इत्युक्ते कः अर्थः, यस्मात् मदधीनं कर्मणां कर्मफलं ज्ञानिनां च ज्ञानफलं धर्मानुसृत अथवा कर्म अनुष्ठानेन धर्मानुसृत कर्म अनुष्ठानेन कर्मफल अपि ज्ञानमार्गेण ये गच्छन्ति तत्रैव एतस्य कर्मफलमपि तं प्रापयति इत्यर्थः। इत्युक्ते धर्मानुसृतरीत्या यस्मात् मदधीनं कर्मिणां कर्मफलं ज्ञानिनां च ज्ञानफलं। कर्म करोति चेदपि धर्मानुसृतरीत्या कर्मानुष्ठानेन तद् कर्मफलेन ज्ञानमार्गे यः चरति तस्य ज्ञानफलं च। कुत्र द्वयमपि भगवतः अधीनमेव, द्वयमपि भगवान् एव ददाति, सः एव प्रदानं करोति। तस्मात् अतो भक्तियोगेन मां ये सेवन्ते ते मत् प्रसादात् ज्ञानप्राप्तिक्रमेण गुणातीतः मोक्षं गच्छन्ति। ये भक्तिमार्गेण अथवा कर्ममार्गेण ये गच्छन्ति ते अपि ज्ञानं प्राप्य ते अपि ज्ञानार्जनं प्राप्नुवन्ति। इत्युक्ते भक्ति इत्युक्ते सेवा रूपेण ये भक्ति योगमार्गेण ये गच्छन्ति अथवा कर्ममार्ग धर्मानुष्ठित रूपेण धर्म अनुश्रुत रूपेण कर्मकरणेन ये गच्छन्ति ते सर्वे अन्ते अंतःकरण शुद्धिः भवति, तेषां तत्र ज्ञानस्य प्रकाशः भवति, ज्ञानप्राप्तिः भवति। ते अपि आत्म तत्त्वस्य अवगमनं प्राप्नुवन्ति, ते अपि आत्मनः विषये अवगच्छन्ति। इत्युक्ते ते अपि मोक्षं
प्राप्नुवन्ति इत्यर्थः। तदेव अत्र शाङ्करभाष्ये आरम्भे वदति, यस्मात् मददीनं कर्मिणां कर्मफलं ज्ञानिनां च ज्ञानफलम् अतो भक्तियोगेन मां ये सेवन्ते ते मत् प्रसादात् ज्ञानप्राप्तिक्रमेण गुणातीतमोक्षं गच्छन्ति। किमु वक्तव्यम् आत्मनः तत्त्वम् एव सम्यक् विजानन्तः इति अतो भगवान् अर्जुनः अपृष्टः अपि आत्मनः तत्त्वं विवक्षुः उवाच ऊर्ध्वमूलम् इत्यादिना। वस्तुतया आचार्यैः किम् उच्यते अत्र, अर्जुनः न पृष्टवान् चेदपि एतत् तेन ज्ञातव्यम् इति कारणेन अर्जुनेन अपृष्टः अपि आत्मनः तत्त्वं विवक्षुः उवाच। विवक्षुः इत्युक्ते वक्तुम् इच्छा, तदेव विवक्षा इति अस्ति। पश्यतु, अर्जुनः न पृष्टवान् तदापि भगवान् आत्मतत्त्वं वदति। कथम् आरम्भं करोति? ऊर्ध्वमूलम् इत्यादिना इति प्रथमतया शाङ्करभाष्ये आचार्यैः सूचितमस्ति। अनन्तरम् इतोपि भाष्यमस्ति, तत्र तावत् वृक्षरूपकल्पना वैराग्यहेतोः संसारस्वरूपं वर्णयति। विरक्तस्य हि संसारात् भगवत्तत्त्वज्ञाने अधिकारो न अन्यस्य इति। अत्र वैराग्य प्राप्ति यदा भवति तदा संसारस्य यथार्थस्वरूपं यद् भवति वृक्षरूपकल्पना स्वीकृत्य अत्र वर्णयति। संसारतः विरक्ति यस्य भवति सः एव भगवतः सम्पूर्णतत्त्वम् आत्मतत्त्वं सः एव प्राप्नोति, अन्ये प्राप्तुं न शक्नुवन्ति। तत् कथम् इति अत्र वदति। किम् ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। एतस्य श्लोकस्य भाष्ये आचार्यः एवं वदति, किम् ऊर्ध्वमूलं कालतः सूक्ष्मत्वात् कारणत्वात् नित्यत्वात् महत्त्वात् च ऊर्ध्वम् उच्यते। ऊर्ध्वम् इति किमर्थं वदति? ऊर्ध्वमूलम् इति अस्ति किल, तत्र ऊर्ध्वमस्ति इति उपरि अस्ति इति केन कारणेन वदति? कालकारणेन, तदेव प्रथमम् इति कारणेन। अनन्तरं तदेव सूक्ष्मम् इति कारणेन, सूक्ष्मत्वात् तस्यैव कारणम्, अन्यत् सर्वं कार्यमेव इति कारणेन, कारणत्वात्। अनन्तरं तदेकमेव नित्यमस्ति तेन कारणेन, तदेव महत् अस्ति तेन कारणेन ऊर्ध्वम् इति उच्यते। तत्र तस्य कथनस्य कारणानि कानि? एकं कालकारणेन, कालतः, अनन्तरं सूक्ष्मकारणेन, अनन्तरं कारणं तदस्ति इति कारणेन, अनन्तरं नित्यं तदस्ति इति कारणेन, अनन्तरं तद् महत् अस्ति इति कारणेन सर्वमे अपि ऊर्ध्वम् इति कथनस्य कारणानि इति वदति। एतेन कारणेन च ऊर्ध्वमुच्यते। पश्यतु, ऊर्ध्वमूलं कथं? कालतः सूक्ष्मत्वात् एकं, कारणत्वात् एकं, नित्यत्वात् इति कारणेन महत्त्वात् च ऊर्ध्वम् इति तत्र वदति। ब्रह्म अव्यक्त मायाशक्तिमत् इति मूलम् अस्य इति सः अयं संसारवृक्षः ऊर्ध्वमूलः। श्रुतेः च ऊर्ध्वमूलोऽवाक्शाख एषो अश्वत्थः सनातनः इति कठोपनिषत् मध्ये अस्ति। तदपि आचार्यैः अत्र प्रतिपादितमस्ति।
महाभारते अपि यद् उक्तमस्ति तदपि अत्र दत्तमस्ति। अव्यक्तमूलप्रभवस्तस्यैवानुग्रहोत्थितः बुद्धिस्कन्दमयश्चैव इन्द्रियान्तरकोटरः महाभूतविशाखश्च विषयैपत्रवांस्तदा धर्माधर्म सुपुष्पश्च सुखदुःखबलोदया आजीव्य सर्वभूतानां ब्रह्मवृक्षसनातनः एतद्ब्रह्मवनं चैव ब्रह्माचरति नित्यशः। वो एतादृशं महाभारते अस्ति, कठोपनिषद मध्ये अस्ति। ततः सर्वम् उदाहरणानि स्वीकृत्य अत्र विवृतमस्ति। एतत् चित्वा च भित्त्वा च ज्ञानेन परमासिना ततश्चात्मरतिं प्राप्य तस्मान्नावर्तते पुनः इति महाभारते वदति। पूर्वं कठोपनिषद् वाक्यम् उद्धृतम्, अनन्तरं महाभारते कथम् एतदेव उदाहरणम् उक्तमस्ति इति शाङ्करभाष्ये आचार्यैः विवृतम्। अनन्तरमपि भाष्यमस्ति। तम् ऊर्ध्वमूलं संसारं मायामयं वृक्षम् अधोशाखम् आहुः। महदहङ्कार तन्मात्रादय शाखाः तव अस्य अधो भवन्ति इति सः अयम् अधशाखः। तम् अधशाखम् न श्वः अपि स्थाता इति अश्वत्थः तं क्षण प्रध्वंसिनम् अश्वत्थं प्राहुः कथयन्ति। अव्ययं संसारमायायाः अनादिकाल प्रवृत्तत्वाद् सः अयं संसारवृक्षः अव्ययः। अनाद्यन्त देहादि संतानाश्रयो हि सुप्रसिद्धः तम् अव्ययम्। एकैकपदस्य विवरणं करोति। अत्र तम् ऊर्ध्वमूलं संसारं, तस्य मूलं कुत्र अस्ति? उपरि अस्ति। कस्य? एतस्य संसारवृक्षस्य। तस्य शाखाः कुत्र सन्ति? मायामयं वृक्षम् अधशाखं, तस्य शाखाः अधः सन्ति। किमस्ति तत्र? अहंकारं, सूक्ष्म महत् अहंकारम्, अनन्तरं प्रथमं ब्रह्मस्वरूपं, तदेव मूलरूपेण वदति तस्य वृक्षस्य। अनन्तरं ऊर्ध्वमूलं संसारं मायामयं वृक्षम् अथ शाखम् आहुः। किम् अस्ति तद्? महदहङ्कार तन्मात्रादय शाखाः। तस्य शाखाः अहङ्कारम्, अनन्तरं महत् अहङ्कारम्, अनन्तरं भूततन्मात्रा, तत्सर्वमेव तस्य शाखाः। तद् अधः अधः आगच्छति, अतः एव ताः शाखाः सन्ति इति वदति। तम् अधशाखम् न श्वः अपि स्थाता इति अश्वत्थः। किमर्थम् अश्वत्थः इति तत्र वदति? श्वः अपि, श्वः इत्युक्ते श्वः परश्वः इति वदामः, श्वः अपि स्थितिः न भवति इति कारणेन क्षणमेव तद् क्षणमात्रेण तस्य नाशः भवति, तदेव अश्वत्थम् इति वदति। किन्तु एतत् कथमस्ति? तस्य मूलं यदस्ति तद् कथमस्ति? नाशरहितः। कथं नाशरहितः इति सूचयति? अत्र अव्ययम् इति पदेन नाशरहितम् इति सूचयति। आदिः नास्ति, अन्तः नास्ति, देहादि यदस्ति तस्य सर्वापि आश्रयरूपेण तिष्ठति। किं? तद् अव्ययस्वरूपमस्ति इत्यादि वदति। एकवारमपि भाष्यं शृणुमः चेत् अर्थावगमनं भवति वा इति पश्यामः। तम् ऊर्ध्वमूलं संसारं
मायामयं वृक्षः अधशाखम् आहु महदहंकार तन्मात्रादयः शाखाः इव अस्य अधो भवन्ति इति सः अयम् अधशाखः तम् अधशाखम् न श्वः विस्थाता इति अश्वत्थः तं क्षण प्रध्वंसिनम् अश्वत्थं प्राहु कथयन्ति अव्ययम् संसारमायायाः अनादिकाल प्रवृत्तत्वाद् सः अयं संसारवृक्षः अव्ययः अनाद्यन्तदेहादि सन्तानाश्रयो हि सुप्रसिद्धः तम् अव्ययम् इति भाष्ये वदति तस्य एव संसारवृक्षस्य इदम् अन्यत् वर्णनम् तस्य एव संसारवृक्षस्य अन्यवर्णनमेव एतदस्ति किं छन्दांसि छादनाद् ऋग्यजुस्साम लक्षणानि यस्य संसारवृक्षस्य पर्णानि पर्णानि इव पर्णानि यथा वृक्षस्य परिरक्षणार्थानि पर्णानि तथा वेदः यदा वृक्षस्य पर्णानि रक्षणं कुर्वन्ति तादृशम् अत्र वेदाः एतत् तत्त्वम् अस्मान् बोधयन्ति इत्यर्थः तथा वेदः संसारवृक्षपरिरक्षणार्थ धर्माधर्मतद्धेतु फलप्रकाशनार्थत्वात् एवमेव धर्माधर्म हेतु तत्सर्वम् उक्त्वा एतस्य वृक्षस्य संरक्षणं कथं वेदाः कुर्वन्ति तादृशरीत्या एव एकस्य वृक्षस्य पर्णानि कथं तस्य वृक्षस्य संरक्षणं कुर्वन्ति तादृशरीत्या वेदाः एतस्य तत्त्वस्य संरक्षणं कुर्वन्ति इति कारणेन एव तत्र छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् इति वदति अनन्तरं किं वदति यदा व्याख्यातं संसारवृक्षं समूलं यः तं वेद सः वेदवित् वेदार्थवित् इत्यर्थः आचार्यः वदति संसारवृक्ष समूलं यः अवगच्छति इत्युक्ते वेदाः अनन्तरं वेदे यदुक्तम् आत्मनः विषये तद् सर्वमपि यः अवगच्छति सः एव वेदार्थवित् तादृशः एव यथार्थज्ञानी अस्ति न हि समूलात् संसारवृक्षात् अस्मात् ज्ञेयः अन्य अणुमात्र अपि अवशिष्टः अस्ति अतः सर्वज्ञः सर्ववेदार्थवित् इति समूलवृक्षः भवति अत्र किं करोति समूलवृक्षस्य अवगमनविषये सः भाष्ये अत्र अस्मान् बोधयति तस्य संसारवृक्षस्य समूलज्ञानम् अस्माभिः प्राप्तव्यम् अणुमात्रमपि अवशेषः न भवति तदेव तादृशं वेदार्थज्ञानं सः एव सर्वज्ञः संसारवृक्षस्य समूलं यः अवगच्छति सः एव साक्षात् ज्ञानी सः एव वेदवित् इति उक्त्वा तस्य भाष्यं समापयति तस्य एतस्य संसारवृक्षस्य अपरा अवयवकल्पना उच्यते एतस्य वृक्षस्य अनन्तर अवयवानां विषये अग्रे वदति अग्रिमश्लोकं स्थापयतु अग्रिमश्लोकं वयं पश्यामः कथं तस्य वर्णनं करोति इति पश्यामः अधश्चोर्ध्वं प्रसृतास्तस्य शाखा गुणः प्रवृद्धा विषयप्रवाला अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके पुनः अपि पठामि अधश्चोर्ध्वं प्रसृतास्तस्य शाखा गुणप्रवृद्धा विषयः
विषयप्रवालाः अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके। कथं पदच्छेदः? अधश्चोर्ध्वम् अधः च ऊर्ध्वं प्रसृतास्तस्य प्रसृताः तस्य शाखा गुणप्रवृद्धाः विषयप्रवालाः अधः च अधश्च अधः च मूलानि अनुसन्ततानि कर्मानुबन्धीनि एव मनुष्यलोके एव कानि पदानि? अधः च ऊर्ध्वं प्रसृताः तस्य शाखाः गुणप्रवृद्धा विषयप्रवालाः अधः च मूलानि अनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके। वयं तस्य पदानाम् अर्थं पश्यामः, पदार्थान् पश्यामः। अधः च, अधः इत्युक्ते अधः इत्येव अर्थः। तथा ऊर्ध्वं सर्वत्र उपरि इत्यर्थः। प्रसृताः प्रसारिताः तस्य कस्य संसार वृक्षस्य शाखाः। के शाखाः? देवाः मनुष्यः तथा तिर्यक्योनिषु विद्यमानाः सर्वे देवाः मनुष्याः अन्य प्राणिनः एते सर्वे एव तस्य शाखारूपेण अत्र वर्णनं करोति। गुणप्रवृद्धाः गुणत्रययुक्ताः गत अध्याये वयं दृष्टवन्तः। एते सर्वे गुणत्रययुक्ताः सन्ति। विषयप्रवालाः इन्द्रियाणि यस्य वृक्षस्य मुकुलाः। तस्य वृक्षस्य मुकुलाः काः? इन्द्रियाणि एव तस्य वृक्षस्य मुकुलाः सन्ति। अधः च अधः तदा मूलानि किम्? अहङ्कारः ममकारः तथा वासनाः अस्य मूलानि। एतत् सर्वमेव मूलानि इति वदन्ति। अहङ्कारः अनन्तरं ममकारः एतत् सर्वमेव तथा तस्य वासनाः च अनुसन्ततानि। वृक्ष तावत् लोकत्रये अपि प्रसृतः। कर्मानुबन्धीनि कर्मानुसारं ये बन्धाः मनुष्यलोके मानवलोके। पदानाम् अर्थावगमनम् अभवत् इति चिन्तयामि। वयम् अग्रे तस्य अन्वयं पश्यामः। कथमेतस्य अन्वयः भवति? तस्य गुणप्रवृद्धाः विषयप्रवालाः शाखाः अधः च ऊर्ध्वं प्रसृताः मनुष्यलोके कर्मानुबन्धीनि मूलानि अपि अधः च ऊर्ध्वम् अनुसन्ततानि इति तस्य अन्वयः। अधश्चोर्ध्वं प्रसृतास्तस्य शाखा गुणप्रवृद्धा विषयप्रवालाः अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके। तस्य गुणप्रवृद्धाः विषयप्रवालाः शाखाः अधः च ऊर्ध्वं च प्रसृताः मनुष्यलोके कर्मानुबन्धीनि मूलानि अपि अधः च ऊर्ध्वम् अनुसन्ततानि। तस्य सामान्य अर्थं तात्पर्यं प्रथमं पश्यामः। एतस्य तात्पर्यं किमस्ति? अस्य वृक्षस्य शाखाः अधः ऊर्ध्वं च सम्यक् प्रसृताः। गुणत्रयम् अस्य पोषकं तथा इन्द्रियाणि अस्य वृक्षस्य मुकुलानि।
मुकुलानि अनन्तरम् उपरि विद्यमानं मूलम् अधः प्राप्नुवन्ति एतत् प्रदर्शयति एवमेव कर्मणः प्रवाहः भवति मनुष्यलोके अस्य मूलम् अग्रे विभिन्नशाखानां निर्माणं करोति तेन च मनुष्यलोके कर्म तस्य च परिणामः सम्भवति कथं तस्य अर्थ विवरणं करोति एकवृक्षेण सह तत्र वर्णनं करोति इत्युक्ते अश्वत्थवृक्षस्य प्रथमं बीजतः तत्र किम् अस्ति मूलं प्रथमं भवति किल ततः शाखाः भवन्ति अधः इत्युक्ते यदा वयम् एकवृक्षं पश्यामः भूमेः अधः तस्य मूलं भवति तदनन्तरम् उपरि तस्य वर्धनं यदा भवति तदनुसृतं किञ्चित् उपरि आगच्छति अनन्तरं सम्यक् प्रसृताः गुणत्रयमेव तस्य पोषकं भवति सत्त्वरजस्तमो गुणैः तस्य पोषणरूपेण तद् भवति अनन्तरं तदा इन्द्रियाणि च अस्य वृक्षस्य मुकुलानि तस्य वृक्षस्य यद् मुकुलानि सन्ति उपरि विद्यमानं मूलम् अधः प्राप्नुवन्ति एतत् प्रदर्शयति एवमेव कथम् एतद् वदति एवमेव अस्माकं कर्मणः प्रवाहः भवति मनुष्यलोके वयं कर्म कुर्मः तस्य फलरूपेण पुनः पुनः अस्माकं जन्म भवति अस्य मूलम् अग्रे विभिन्नशाखानां निर्माणं करोति तेन च मनुष्यलोके कर्म तस्य च परिणामः सम्भवति इति सामान्यरूपेण अत्र अर्थस्य चिन्तनं वयं कृतवन्तः वृक्षेण सह तस्य तोलनं करोति वृक्षस्य परब्रह्म तत्त्वं यदस्ति तद् तस्य मूलम् इति वदति ततः शाखारूपेण आगच्छति शाखारूपेण आगत्य अनन्तरं पर्णानि भवन्ति तस्य मुकुलानि भवन्ति वृक्षे एतत् सर्वं वयं द्रष्टुं शक्नुमः तादृशमेव तद् यद् परमार्थतत्त्वम् अस्ति ततः प्रथमं शाखारूपेण आगच्छति तत्र पर्णानि भवन्ति तत्र मुकुलानि भवन्ति तादृशरीत्या एव तस्य पर्णानां मुकुलानाम् अथवा तस्य वृक्षस्य पोषकरूपेण किं भवति गुणत्रय सत्त्वरजस्तमो गुणैः पोषितः भवति अनन्तरं कर्म भवति इन्द्रियाणि तत्र कार्यं कुर्वन्ति तदनुसृत जीवनकारणेन अस्माकं कर्मफलं तत्र इच्छा पुनः जन्म एतादृश शाखाः पुनः पुनः तत्र सम्भवन्ति इति वदति भाष्ये आचार्यैः किम् उक्तम् इति पश्यामः अधश्चोर्ध्वं प्रसृतास्तस्य शाखा गुणप्रवृद्धा विषयप्रवाला अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके कथमस्ति शङ्करभाष्ये अधो मनुष्यादिभ्यो यावद् स्थावरम् ऊर्ध्वं च यावत् ब्रह्मणः विश्वसृजो धाम इति एतत् अन्तम् यथा कर्म यथा श्रुतं कठोपनिषत् मध्ये अस्ति ज्ञानकर्मफलानि तस्य वृक्षस्य शाखाः इव शाखाः प्रसृताः प्रगदाः गुणप्रवृद्धाः गुणैः सत्त्वरजस्तमोभिः प्रवृद्धाः स्थूलीकृताः उपादानभूतैः विषयप्रवालाः विषयाः शब्दादयः प्रवालाः इव देहादिकर्मफलेभ्यः शाखाभ्यः अंकुरीभवन्ति इव तेन विषयप्रवाला शाखाः इति भाष्ये वदति
किं वदति अधः इत्युक्ते अधोभागे मनुष्यादि यद् यद् वर्गाः सन्ति इत्युक्ते वयं पूर्वं दृष्टवन्तः किल मनुष्यादि इत्युक्ते मनुष्यः देवाः मनुष्याः तिर्यक् जन्तवः तत्सर्वं तदेव अथो मनुष्यादिभ्यो यावद् स्थावरम् ऊर्ध्वं च अधः किमस्ति मनुष्यादिभ्यो मनुष्यादि वर्ग यदि यदस्ति तत्सर्वं स्थावर इत्युक्ते वृक्ष पर्यन्तं स्थावर जङ्गम द्विविधमस्ति किल तत्र वृक्षपर्यन्तं यदि यद् सन्ति सर्वे जीविनः तेषां स्थानम् ऊर्ध्वं तद् सृष्टा यः अस्ति ब्रह्म तस्य वासस्थानपर्यन्तम् अधोर्ध्व लोकाः ये सन्ति तत्सर्वं तस्य कर्मलक्षणानि ज्ञानम् अनुसृत्य एव भवति इति कठोपनिषत् मध्ये यदस्ति तदुदाहरणरूपेण अत्र दत्त्वा ज्ञान कर्म एतत् सर्वं तस्य वृक्षस्य शाखाः इव भवन्ति संसारवृक्षस्य शाखाः एव एते सर्वे अनन्तरं सत्त्वरजस्तमो गुणादयः तस्य किं भवति पोषकरूपेण तद् भवति एतत् सर्वं स्वीकृत्य एकवटवृक्षः इव सर्वत्र प्रसृतमस्ति तस्य शाखाः दृढं भवति अनन्तरं तस्य पर्णानि अस्माकम् इन्द्रियाणि भवति किल शब्दादि विषय रूपाणि तदेव तस्य मुकुलानि इव देहादि कर्म फलरूपेण संसारवृक्षस्य अंकुरम् इव तत्सर्वं पल्लवम् इव तत्सर्वम् अत्र भवति इति तस्य वृक्षस्य एक अन्य चित्रम् अस्माकं कृते ददाति भाष्ये किं वदति अथो मनुष्यादिभ्यो यावद् स्थावरम् ऊर्ध्वं च यावद् ब्रह्मणः विश्वसृजो धाम इति एतत् अन्तं यथा कर्म यथा श्रुतम् इति कठोपनिषत् ज्ञानकर्मफलानि तस्य वृक्षस्य शाखा इव शाखाः प्रसृताः प्रगताः गुणप्रवृद्धाः गुणैः सत्वरजस्तमोभिः प्रवृद्धाः स्थूलीकृताः उपादानभूतैः विषयप्रवालाः विषयाः शब्दादयप्रवालाः इव देहादिकर्मफलेभ्यः शाखाभ्यः अंकुरीभवन्ति इव तेन विषयप्रवाला शाखाः इति प्रत्येकं पदस्य अर्थं स्वीकृत्य दत्तवान् संसारवृक्षस्य परममूलम् उपादानकारणं पूर्वम् उक्तम् अथ इदानीं कर्मफल जनित रागद्वेषादि वासनामूलानि इव धर्माधर्म प्रवृत्ति कारणानि अवान्तरभावीनि तानि अधः च देवाद्यपेक्षया मूलानि अनुसन्ततानि अनुप्रविष्टानि कर्मानुबन्धीनि कर्मधर्माधर्म लक्षणम् अनुबन्ध पश्चाद्भावी येषाम् उद्भूतिम् अनु उद्भवति इति तानि कर्मानुबन्धीनि मनुष्यलोके विशेषतः अत्र हि मनुष्याणां कर्माधिकार प्रसिद्धः एवं भाष्ये आचार्यैः विवृतं किमुक्तं संसारवृक्षस्य मूलं यदस्ति तदेव उपादानकारणत्वेन अत्र वदति अनन्तरं कर्म फलकारणेन किं किं भवति रागद्वेषादि कारणैः तस्य धर्म अधर्म स्वभाव प्रवृत्ति कारणेन संसारवृक्षस्य लघु लघु शाखाः लघु लघु मूलानि यद् दृढं मूलमस्ति तद् प्रथमम् उक्तम्
तदनन्तरं लघु लघु मूलकारणानि उक्तम्। कर्माणां प्रचोदनं करोति अधः किल देवलोकस्य अपेक्षया मनुष्यकुलं प्रति तस्य वर्धनं भवति। धर्माधर्मस्वभावः अस्ति तस्य लघु लघु कर्मकारणेन, तदेव लघु लघु मूलानि इति वदन्ति। तस्य अनुवर्तनरूपेण रागद्वेषादि कारणेन विशिष्य मनुष्य लोके कर्माधिकारम् अत्र प्रसिद्धमस्ति इति वदति। अग्रिमश्लोके तद् व्यक्ततया बोधयति। इत्युक्ते एकस्मिन् वृक्षे कथं तद् भवति, उपरि मूलम् इति किमर्थम् उक्तमस्ति, मूलम् एव तस्य कारणं किल, तस्य दृढं यद् प्रधान मूलम् एकं भवति किल, तदनन्तरं लघु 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 मूलस्वरूपीणि भवन्ति, उपरि एव तत्सर्वं। ततः पुनः पुनः अधः यदा आगच्छति तत्र ऊर्ध्वमूलम् अधशाखम् अश्वत्थं प्राहुरव्ययम् इति प्रथम श्लोके यद् वर्णितं ततोपि सूक्ष्मतया वदति। अथश्चोर्ध्वं प्रसृतास्तस्य शाखा गुणप्रवृद्धा विषयप्रवाला अथश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके। कर्म फलं कर्मफलं तद् सर्वं मनुष्यम् अस्मत्सदृशजनान् अस्मिन् लोके एव बन्धनं कृत्वा स्थापयन्ति इति तत्र भगवान् बोधयति। इत्युक्ते एकवृक्षेण सह तस्य तोलनं करोति, वृक्षस्य अत्यन्तप्रधानं यदस्ति मूलं भवति, तदनन्तरं शाखारूपेण महत् अहङ्कार तद् सृष्टिक्रमः अस्ति किल, तद् सूचयति। ततः देवलोकपर्यन्तं देवाः तत् सूचयति, तदनन्तरं मनुष्याः भवन्ति तत् सूचयति। कर्मफलं तत्सर्वं तस्य वृक्षस्य पर्णानि मुकुलानि इत्यादि। मुकुलं भवति चेत् किं भवति, तदा पुनः अपि सृष्टिः भवति। कर्म भवति, कर्म वयं कुर्मः, कर्मफलानि भवन्ति। कर्मफलानि यदा अत्र अस्माकम् आसक्तिः भवति पुनः अपि जन्म भवति। एतस्य चक्रस्य कथं तस्य अग्रे गमनम् इति अत्र वदति। तस्य एतस्य अध्यायस्य विषयः अपि किञ्चित् अगाधविषयः अस्ति। तस्मात् वयं सम्यक् श्रद्धां कुर्मः चेदेव वयम् अवगन्तुं शक्नुमः। शाङ्करभाष्यपठनसमये अस्माभिः किं द्रष्टव्यम् इत्युक्ते तत्र एकैकपदमपि स्वीकृत्य तस्य कथम् एवम् अर्थः भवति, तस्य कारणं किम् इति आचार्यैः प्रतिपादितमस्ति। तद् अस्माभिः स्पष्टतया तत्र द्रष्टव्यम् अस्ति। अद्य इदानीं समयः जातः अस्ति, वयमत्र अद्य समापयामः। अग्रिमसत्रे अपि भवन्तः सर्वे अपि आगच्छन्तु। अन्यजनान् अपि ये संस्कृतं श्रुत्वा अवगच्छन्ति तादृशजनान् अपि वर्गं प्रति आगच्छन्तु इति भवन्तः प्रयत्नं कुर्वन्तु। तदा एव अस्माकं एषः वर्गः वयम् उत्तमरीत्या नेतुं शक्नुमः। अग्रिमसप्ताहे इतोपि स्पष्टतया वयं श्लोकानाम् अर्थचिन्तनं कुर्मः। इदानीम् अत्र वयं
समापयामः। सर्वेषां नमस्कारः। ये भारते सन्ति तेषां सर्वेषां सुप्रभातं। ये अमेरिकातः वा अन्यस्थानतः सन्ति तेषां सर्वेषां शुभरात्रिः। सम्यक् गीतां चिन्तयन्तः भवन्तः सर्वे तत्र निद्रां कुर्वन्तु। वयम् अत्र अद्य समापयामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। सुप्रभातं जी, धन्यवादः, नमस्ते। ధన్యవాదాలు. ధన్యవాదాలు. నమో నమః. ధన్యవాదः. सुप्रभातं। ధన్యవాదः. धन्यवादाः सर्वेषां। धन्यवादाः ధన్యవాదः. धन्यवादाः। अग्रिमसप्ताहे मिलामः। भवन्तः तदान्यानपि सूचयन्तु। वर्गः चलति। अस्तु. धन्यवादाः. अस्तु, मिलामः।